श्रीगुरुभ्यो नमः। हरिः ओम्। प्रजापतिरकामयता प्रजापतिरिति प्रजापतिः अकामयत प्रजाः प्रजासृजेय प्रजा इति प्रजाः सृजेयेति इति सः सतपः तपोतप्यत अतप्यत सः सर्पान् सर्पानसृजत असृजत सः सोकामयत अकामयत प्रजाः प्रजासृजेय प्रजा इति प्रजाः सृजेयेति इति सः सद्वितीयम् द्वितीयमतप्यत अतप्यत सः सवयागुंसि वयागस्य सृजत असृजत सः सोकामयत अकामयत प्रजाः प्रजासृजेय प्रजा इति प्रजाः सृजेयेति इति सः सतृतीयम् तृतीयमतप्यत अतप्यत सः स एतम् दीक्षितवादमपश्यत् दीक्षितवादमिति दीक्षितवादम् अपश्यत्तम् तमवदत् अवदत्ततः ततो वै सः स प्रजाः प्रजा असृजत प्रजा इति प्रजाः असृजत यत्तपः तपस्तप्त्वा तप्त्वा दीक्षितवादम् वदति दीक्षितवादमिति दीक्षितवादम् वदति प्रजाः प्रजा एव प्रजा इति प्रजाः एव तद्यजमानः यजमानः सृजते यद्वै दीक्षितः दीक्षितो अमेध्यम् अस्मात् दीक्षा क्रामति नीलमस्य हरः हरो एत्यबद्धम् मनो दरिद्रम् चक्षुः सूर्यो ज्योतिषाग्श्रेष्ठः श्रेष्ठो दीक्षे हासीरिति इत्याह अस्मात् दीक्षा अपक्रामति नास्य अस्य नीलम्
न हरः हरो व्येति एति यत् यद्वै वैदीक्षितम् दीक्षितमभिवर्षति अभिवर्षति दिव्याः अभिवर्षतीत्यभिवर्षति दिव्या आपः आपोशान्ताः अशान्ता ओजः ओजो बलम् बलम् दीक्षाम् दीक्षान्तपः तपोस्य अस्य निर्घ्नन्ति घ्नन्त्युन्दतीः उन्दतीर्बलम् बलम् धत्ता धत्तौजः ओजो धत्ता धत्तबलम् बलम् धत्ता धत्तमा मे दीक्षाम् दीक्षाम् मा तपः तपोनिः निर्वधिष्ठ वधिष्ठेति इत्याह आहैतत् एतदेव एव सर्वम् सर्वमात्मन् आत्मन् धत्ते धत्ते नास्य अस्यौजः ओजो बलम् बलम् न दीक्षाम् दीक्षाम् न तपः तपोनिः निर्घ्नन्ति घ्नन्त्यग्निः वै दीक्षितस्य देवता सह सोऽस्मात् अस्मादेतरिहि तिरः तिर इव यर्हि याति तमीश्वरम् ईश्वरगुं रक्षागुंसि हन्तोर्भद्रात् अभिश्रेयः श्रेयः प्रेहि बृहस्पतिः पुर एतेति पुरः एता ते अस्त्विति इत्याह आह ब्रह्म वै देवानां बृहस्पतिस्तम् अन्वारभते सः अन्वारभत इत्यनो आरभते स एनगुंसम् सम्पारयति पारयत्या इदमगन्म देवयजनम् पृथिव्याः देवयजनमिति देवयजनम् पृथिव्या इति इत्याह आह देवयजनगुंहि देवयजनमिति देवयजनम् ह्येषः एष पृथिव्या आगच्छति यः आगच्छतीत्यागच्छति यो यजते
यजते विश्वे विश्वे देवाः देवायत् यदजुषन्त अजुषन्त पूर्वे पूर्व इति इत्याह आह विश्वे विश्वे हि एतद्देवाः देवा जोषयन्ते जोषयन्ते यत् यद्ब्राह्मणाः ब्राह्मणा ऋक्सामाभ्याम् यजुषा ऋक्सामाभ्यामित्यर्क्सामाभ्याम् यजुषा सन्तरन्तः सन्तरन्त इति सन्तरन्तः इत्याह आहर्क्सामाभ्याम् ऋक्सामाभ्यागुंहि ऋक्सामाभ्यामित्यर्क्सामाभ्याम् ह्येषः एष यजुषा यजुषा सन्तरति सन्तरति यः सन्तरतीति सन्तरति यो यजते यजते रायः रायस्पोषेण पोषेण समिषा इषा मदेम मदेमेति इत्याह आहाशिषम् आशिषमेव आशिषमित्याशिषम् एवैताम् एतामा आशास्ते शास्त इति शास्ते एष ते गायत्रः गायत्रो भागः भाग इति मे सोमाय ब्रूतात् ब्रूतादेशः एष ते त्रैष्टुभः त्रैष्टुभो जागतः जागतो भागः भाग इति मे सोमाय ब्रूतात् ब्रूतात् छन्दोमानागुं साम्राज्यम् छन्दोमानामिति छन्दः मानाम् साम्राज्यम् गच्छ साम्राज्यमिति साम्राज्यम् गच्छेति इति मे सोमाय ब्रूतात् ब्रूताद्यः यो वै सोमगुं राजानगुं साम्राज्यम् लोकम् साम्राज्यमिति साम्राज्यम् लोकम् गमयित्वा क्रीणाति गच्छति स्वानागुं साम्राज्यम् छन्दागुंसि साम्राज्यमिति साम्राज्यम् छन्दागुंसि खलु वै सोमस्य राज्ञः साम्राज्यः साम्राज्यो लोकः साम्राज्य इति साम्राज्यः
लोकः पुरस्तात् पुरस्तात् सोमस्य क्रयात् अभिमन्त्रयेत मन्त्रयेत साम्राज्यमिति साम्राज्यम् एवैनम् लोकम् गमयित्वा क्रीणाति गच्छति स्वानागुं साम्राज्यमिति साम्राज्यम् यो वै तानूनत्रस्य प्रतिष्ठाम् वेद प्रतिष्ठामिति प्रतिष्ठाम् वेद प्रत्येव तिष्ठति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न प्राश्न्यन्तीति प्राश्न्यन्ति न जुह्वत्यथ अथ क्व तानूनत्रम् प्रति तानूनत्रमिति तानूनत्रम् तिष्ठतीति इति प्रजापतौ मनसि प्रजापताविति प्रजापतौ मनसीति इति ब्रूयात् त्रिरव जिघ्रेत् प्रजापतौ त्वा प्रजापताविति प्रजापतौ त्वा मनसि जुहोमीति एषा वै तानूनत्रस्य प्रतिष्ठा तानूनत्रस्येति तानूनत्रस्य प्रतिष्ठायः प्रतिष्ठेति प्रतिष्ठा य एवं वेद प्रत्येव तिष्ठति यः यो वै वा अध्वर्योः प्रतिष्ठाम् वेद प्रतिष्ठामिति प्रतिष्ठाम् वेद प्रत्येव तिष्ठति यतो मन्येतानभिक्रम्य होष्यामि अनभिक्रम्येत्यनभिक्रम्य होष्यामीति इति तिष्ठन्ना आश्रावयेत् एषा वै वा अध्वर्योः प्रतिष्ठायाः प्रतिष्ठेति प्रतिष्ठा य एवं वेद प्रत्येव
उपतिष्ठति तिष्ठति यत् यदभिक्रम्य अभिक्रम्य जुहुयात् अभिक्रम्येत्यभिक्रम्य जुहुयात् प्रतिष्ठायाः प्रतिष्ठाया इयात् प्रतिष्ठाया इति प्रतिष्ठायाः इयात् तस्मात् तस्मात् समानत्र तिष्ठता तिष्ठता होतव्यम् होतव्यम् प्रतिष्ठित्यै प्रतिष्ठित्यै यः प्रतिष्ठित्या इति प्रतिष्ठित्यै यो वै वा अध्वर्योः अध्वर्यो स्वं वेद वेदस्ववान् स्ववानेव स्ववानिति स्ववान् एव भवति भवति सृक् सृग्वै वा अस्य अस्य स्वं वायव्यम् वायव्यमस्य अस्य स्वं चमसः चमसोऽस्य अस्य स्वं यद्वायव्यम् वायव्यम् वा चमसं वा वानन्वारभ्य अनन्वारभ्य श्रावयेत् अनन्वारभ्येत्यननो आरभ्य आश्रावयेत् स्वात् आश्रावयेदित्याश्रावयेत् स्वादियात् इयात् तस्मात् तस्मादन्वारभ्य अन्वारभ्याश्राव्यम् अन्वारभ्येत्यनो आरभ्य आश्राव्यग्स्वात् आश्राव्यमित्याश्राव्यम् स्वादेव एव नैति एति यः यो वै सोममप्रतिष्ठाप्य अप्रतिष्ठाप्य स्तोत्रम् अप्रतिष्ठाप्येत्यप्रतिष्ठाप्य स्तोत्रमुपाकरोति उपाकरोत्यप्रतिष्ठितः उपाकरोतीत्युपाकरोति अप्रतिष्ठितः सोमः अप्रतिष्ठित इत्यप्रतिष्ठितः सोमो भवति भवत्यप्रतिष्ठितः अप्रतिष्ठितस्तोमः अप्रतिष्ठित इत्यप्रतिष्ठितः सोमो प्रतिष्ठितानि अप्रतिष्ठितान्युक्तानि अप्रतिष्ठितानीत्यप्रतिष्ठितानि उक्तान्यप्रतिष्ठितः अप्रतिष्ठितो यजमानः अप्रतिष्ठित इत्यप्रतिष्ठितः यजमानो प्रतिष्ठितः अप्रतिष्ठितोऽध्वर्युः अप्रतिष्ठित इत्यप्रतिष्ठितः अध्वर्युर्वायव्यम् वायव्यम् वै सोमस्य प्रतिष्ठा प्रतिष्ठा चमसः प्रतिष्ठेति प्रतिष्ठा चमसोऽस्य अस्य प्रतिष्ठा प्रतिष्ठा सोमः प्रतिष्ठेति प्रतिष्ठा सोमस्तोमस्य स्तोमः
स्तोम उक्थानां ग्रहं वा गृहीत्वा चमसं वा उन्नीय स्तोत्रम् उन्नीयेत्युत नीय स्तोत्रमुपाकुर्यात् आकुर्यादित्युपाकुर्यात् प्रत्येव सोमग्र स्थापयति स्तोमं प्रति प्रत्युक्थानि यजमानस्तिष्ठति प्रति प्रत्यध्वर्युः अध्वर्युरित्यध्वर्युः यज्ञं वै वा एतत् संभरन्ति यत् सोमक्रयण्यै भदम् सोमक्रयण्या इति सोमक्रयण्यै पदं यज्ञमुखगुंहविद्धाने यज्ञमुखमिति यज्ञमुखम् हविर्धाने हविर्धाने इति हविः धाने यरिः हविर्धाने प्राची हविर्धाने इति हविः धाने प्राची प्रवर्तयेयुः प्राची इति प्राची प्रवर्तयेयुस्तर्हि प्रवर्तयेयुरिति प्रवर्तयेयुः तर्हि तेनाक्षमुपाञ्ज्यात् यज्ञमुखे यज्ञमुख एव यज्ञमुख इति यज्ञमुखे एव यज्ञमनो सन्तनोति प्राञ्चमग्निं प्रहरन्ति हरन्त्युत् पत्नीमा आनयन्ति नयन्त्यनो अनागुंसि प्रवर्तयन्ति वर्तयन्त्यथा अथ वै वा अस्यैषः एष धिष्णियः धिष्णियो हीयते सः सोनु अनुध्यायति ध्यायति सः स ईश्वरो रुद्रः रुद्रो भूत्वा प्रजां प्रजामिति पशून् यजमानस्य शमयितोर्यर्हि पशुमाप्रीतमुदञ्चम् प्रीतम् उदञ्चन्नयन्ति तर्हि तस्य पशुश्रपणगुंहरेत् पशुश्रपणमिति पशुश्रपणम् हरेतेन तेनैव एवैनम्
एनं भागिनं करोति करोति यजमानः यजमानो वै वा आहवनीयः आहवनीयो यजमानम् आहवनीय इत्याहवनीयः यजमानं वै वा एतद्वि विकर्षन्ते कर्षन्ते यत् यदाहवनीयात् आहवनीयात् पशुश्रवणम् आहवनीयादित्याहवनीयात् पशुश्रवणगुं हरन्ति पशुश्रवणमिति पशुश्रवणम् हरन्ति सः स वा वैव एव स्यात् स्यान्निर्मन्थ्यम् निर्मन्थ्यम् वा निर्मन्थ्यमिति मन्थ्यम् वा कुर्यात् यजमानस्य सात्मत्वाय यदि सात्मत्वायेति सात्मत्वाय यदि पशोरवदानम् अवदानम् नश्येत् अवदानमित्यवदानम् नश्येदाज्यस्य आज्यस्य प्रत्याख्यायमिति प्रति आख्यायम् अवद्येत् सा सैव एव ततः प्रायश्चित्तिर्ये ये पशुम् विमथ्नीरन् यः विमथ्नीरन्निति विमथ्नीरन् यस्तान् कामयेतार्तिम् आर्चेयुः ऋच्छेयुरिति कुविदङ्गेति इति नमो वृत्तिवत्यर्चा नमो वृत्तिवत्येति नमो वृत्तिवत्या आग्नेध्रे जुहुयात् आग्नेध्र इत्याग्नि इध्रे जुहुयान्नमो वृत्तिमेव नमो वृत्तिमिति नमः वृत्तिम् एषाम् वृन्ते ताजगार्तिम् आर्चन्ति ऋच्छन्तीत्यर्च्छन्ति प्रजापतेर्जायमानाः प्रजापतेरिति प्रजापतेः जायमानाः प्रजाः प्रजाजाताः प्रजा इति प्रजाः जाताश्च च याः या इमा इतीमाः तस्मै प्रवेदय चिकित्वा गुम् मन्यतामिति मन्यताम् इमम् पशुम् पशुपते ते पशुपत इति पशुपते
अद्य बध्नामि बध्नाम्यग्रे अग्रे सुकृतस्य मध्ये सुकृतस्येति सुकृतस्य मध्य इति मध्ये अनुमन्यस्व मन्यस्व सुयजा यजामा सुयजेति सुयजा यजामजुष्टम् देवानामिदम् अस्तु हव्यमिति हव्यम् प्रजानन्त इति प्रजानन्तः गृह्णन्ति पूर्वे प्राणमङ्गेभ्यः प्राणमिति अङ्गेभ्यः पर्याचरन्तम् आचरन्तमित्याचरन्तम् सुवर्गं सुवर्गमिति सुवहागम् याहि पथिभिर्देवयानैः पथिभिरिति पथिभिः देवयानैरोषधीषु देवयानैरिति देवयानैः ओषधीषु प्रतिष्ठा शरीरैरिति शरीरैः येषामीशे ईशे पशुपतिः पशुपतिरिति पशुपतिः पशूनाम् चतुष्पदामुता चतुष्पदामिति चतुःपदाम् उत च द्विपदामिति द्विपदाम् निष्क्रीतोऽयम् निष्क्रीत इति निःक्रीतः अयम् यज्ञियम् भागमेतो रायः रायस्पोषाः पोषा यजमानस्य सन्विति सन्तु ये बध्यमानमनु अनुबध्यमानाः बध्यमाना अभ्यैक्षन्त मनसा अभ्यैक्षन्तेत्यभ्यैक्षन्त मनसा चक्षुषा च चेति च अग्निस्तान् तागुम् अग्रे प्रमुमोक्तो देवः प्रजापतिः प्रजया प्रजापतिरिति प्रजापतिः प्रजया संविधानः प्रजयेति प्रजया संविधान इति संविधानः आरण्याः पशवो विश्वरूपाः विश्वरूपा इति विश्वरूपाः विरूपाः सन्तः विरूपा इति विरूपाः सन्तो बहुधैकरूपाः बहुधेति बहुधा एकरूपा इत्येकरूपाः वायुस्तान् तागुम् अग्रे प्रमुमोक्तु देवः
देवः प्रजापतिः प्रजापतिः प्रजया प्रजापतिरिति प्रजापतिः प्रजया संविधानः प्रजयेति प्रजया संविधान इति संविधानः प्रमुञ्चमाना भुवनस्य प्रमुञ्चमाना इति प्रमुञ्चमानाः भुवनस्य रेतः रेतो गातुम् गातुम् धत्त धत्त यजमानाय यजमानाय देवाः देवा इति देवाः उपाकृतगुं शशमानम् उपाकृतमित्युपाकृतम् शशमानय्यत् यदस्थात् अस्थाज्जीवम् जीवन् देवानामपि अप्येतु पाथः पाथ इति पाथः नाना प्राणः प्राणो यजमानस्य प्राण इति प्राणः यजमानस्य पशुना पशुना यज्ञः यज्ञो देवेभिः देवेभिः सह सह देवयानः देवयान इति देवयानः जीवन् देवानामपि अप्येतो पाथः पाथः सत्याः सत्याः सन्तो सन्तो यजमानस्य कामाः कामा इति कामाः यत्पशुः पशुर्मायुम् मायुमकृष अकृतोरः उरो वा पद्भिः पद्भिराहते पद्भिरिति पद्भिः आहत इत्याहते अग्निर्मा तस्मात् तस्मादेन सह येन सो विश्वात् विश्वान्मुञ्चतु मुञ्चत्वगोहसः अगोहस इत्यगोहसः शमितार उपेतन उपेतन यज्ञम् उपेतनेत्युपेतन यज्ञम् देवेभिः देवेभिरिन्वितम् इन्वितमितीन्वितम् पाशात् पशुम् पशुम् प्रमुञ्चत मुञ्चत बन्धात् यज्ञपतिम् यज्ञपतिम् यज्ञपतिमिति यज्ञपतिम् परीति अदितिः पाशम् पाशम् प्रमुमोक्तु मुमोक्त्वेतम् एतन्नमः नमः पशुभ्यः पशुभ्यः पशुपतये पशुभ्य इति पशुभ्यः पशुपतये करोमि पशुपतय इति पशुपतये करोमीति करोमि अरातीयन्तमधरम् अधरम् कृणोमि कृणोमि यम् विष्मः विष्मस्तस्मिन् तस्मिन् प्रतिमुञ्चामि मुञ्चामि पाशम् पाशमिति पाशम् त्वामु उते ते दधिरे हव्यवाहम् हव्यवाहगुम् श्रुतम् कर्तारम् हव्यवाहमिति हव्यवाहम् श्रुतम् कर्तारमुत श्रुतम् कर्तारमिति श्रुतम् कर्तारम् उत यज्ञियम्
यज्ञियम् च चेति च अग्ने सदक्षः सदक्षः सतनुः सदक्ष इति स दक्षः सतनुरुहि सतनुरिति स तनुः हि भूत्वा भूत्वाथ अथ हव्या हव्या जातवेदः जातवेदो जुषस्व जातवेद इति जातवेदः जुषस्वेति जुषस्व जातवेदो वपया जातवेद इति जातवेदः वपया गच्छ गच्छ देवान् देवान् त्वं त्वगुंहि हि होता होता प्रथमः प्रथमो बभूथ बभूथेति बभूथ घृतेन त्वं त्वं तनुवः तनुवो वर्धयस्व वर्धयस्व स्वाहा घृतम् स्वाहा घृतगं हविः स्वाहा घृतमिति स्वाहा घृतम् हविरदन्तो अदन्तु देवाः देवा इति देवाः स्वाहा देवेभ्यः देवेभ्यो देवेभ्यः देवेभ्यः स्वाहा स्वाहेति स्वाहा श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्री